ॐ अथ श्री कार्तवीर्यद्वादशनामस्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली। सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते धनस्तत्र वशं गतः। आनयत्याशु दूरस्थं क्षेमलाभायुतं प्रियं। कार्तवीर्य महाबाहो सर्वारिष्टविबर्हण। सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु सशरं महितं सचापरक्ताम्बररक्तकिरीटकुण्डलं। चोरादिदुष्टभयनाशयिष्टिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं। वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली। सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते धनस्तत्र वशं गतः। आनयत्याशु दूरस्थं क्षेमलाभायुतं प्रियं। कार्तवीर्य महाबाहो सर्वारिष्टविबर्हण। सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु सशरं महितं सचापरक्ताम्बररक्तकिरीटकुण्डलं। चोरादिदुष्टभयनाशयिष्टिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं। वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली। सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते धनस्तत्र वशं गतः। आनयत्याशु दूरस्थं क्षेमलाभायुतं प्रियं। कार्तवीर्य महाबाहो सर्वारिष्टविबर्हण। सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु सशरं महितं सचापरक्ताम्बररक्तकिरीटकुण्डलं। चोरादिदुष्टभयनाशयिष्टिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं। वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण। गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते धनस्तत्र वशं गतः। आनयत्यासु दूरस्थं क्षेमलाभायुतं प्रियं कार्तवीर्य महाबाहो सर्वदिष्टविबर्हणा सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु ससरम्यहैतं सचापरक्ताम्बररक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशैष्ठिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते धनस्तत्र वशं गतः। आनयत्यासु दूरस्थं क्षेमलाभायुतं प्रियं कार्तवीर्य महाबाहो सर्वदिष्टविबर्हणा सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु ससरम्यहैतं सचापरक्ताम्बररक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशैष्ठिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते धनस्तत्र वशं गतः। आनयत्यासु दूरस्थं क्षेमलाभायुतं प्रियं कार्तवीर्य महाबाहो सर्वदिष्टविबर्हणा सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु ससरम्यहैतं सचापरक्ताम्बररक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशैष्ठिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते धनस्तत्रावशं गतः। आनयत्यासु दूरस्थं क्षेमलाभायुतं प्रियं। कार्तवीर्य महाबाहो सर्वदिष्टविवर्हणा। सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु ससरम्यहैतं सचापरक्ताम्बररक्तकिरीटकुण्डलं। चोरादिदुष्टभयनाशैष्ठिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं। वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यखलद्वैषी कृतवीर्यसुतो बली। सहस्रबाहुः शत्रुघ्नो रक्तवासा धनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्मर्तुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते धनस्तत्रावशं गतः। आनयत्यासु दूरस्थं क्षेमलाभायुतं प्रियं। कार्तवीर्य महाबाहो सर्वदिष्टविवर्हणा। सर्वं रक्ष सदा तिष्ठ दुष्टान्नाशय पाहि माम्। सहस्रबाहु ससरम्यहैतं सचापरक्ताम्बररक्तकिरीटकुण्डलं। चोरादिदुष्टभयनाशैष्ठिदं तं ध्यायेत् महाबलविजृम्भितकार्तवीर्यं। यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्। हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं। वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। इति श्री कार्तवीर्यद्वादशनामस्तोत्रं सम्पूर्णम्।